पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि
कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः
कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां
कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद
यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन
मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां
प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं
नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां
कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद
यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं
दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते
कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां
कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः
कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादायन्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां
कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद यदादाय न्यस्तं दृशदिदयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्याम् उभयमनकाले पुरभिद
यदादाय न्यस्तं दृशति दयमानेन मनसा